श्रीविनायकाष्टकम्। एकदन्तमीशपुत्रिमाकुवाहमीश्वरम् विघ्नसङ्घध्वान्तसूर्यमन्तरायनायकम् अच्युताद्यशेषदेव पूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। कामरूपधारिणम् नागयज्ञसूत्रिणम् कुङ्कुमोत्थकाय कान्तिशोभितम् वराननम् काञ्चनाभिभास्वरम् च वासवादिवन्दितम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितम् नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम् नन्दगोपनागराज पूर्वकैर्नमस्कृतम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। सर्पवेष्टितोदरम् च सर्पमालधारिणम् शङ्करादिपूजितम् शिवात्मजम् सुखात्मकम् सावधानतारकम् सरस्वती प्रदायकम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। विघ्नमत्तिनागसिंहमोक्रिनेत्रिनासिकम् विघ्नमेघजालनाशकारि चण्डमारुतम् विघ्नदाववह्निवारि वारि वारि वाहकम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। विघ्नसिन्धुवाटवाग्निमिन्दुखण्डमण्डितम् विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितम् शूर्पकर्णवक्रतुण्डकुम्भदण्डशोभितम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकम् उक्तिमुक्तियुक्तिशान्तियुक्तपूजितम् विभुम् देवदेववंशवृद्धिसिद्धिसाधकम् मुदा विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। देवदैत्ययोगिसिद्धचारणाभिसेवितम् सर्पखेटभोजभूतसङ्घसाधुवेष्टितम् ईप्सितार्थदायकम् विशेषकर्मकारकम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। श्रीविनायकाष्टकम् हि शङ्करेण निर्मितम् शङ्करस्य सौख्यदम् भक्तविघ्ननाशकम् ये पठन्ति सादरम् समस्तसिद्धिदम् स्तवम् ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति शम्। एकदन्तमीशपुत्रिमाकुवाहमीश्वरम् विघ्नसङ्घध्वान्तसूर्यमन्तरायनायकम् अच्युताद्यशेषदेव पूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। कामरूपधारिणम् नागयज्ञसूत्रिणम् कुङ्कुमोत्थकाय कान्तिशोभितम् वराननम् काञ्चनाभिभास्वरम् च वासवादिवन्दितम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितम् नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम् नन्दगोपनागराज पूर्वकैर्नमस्कृतम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। सर्पवेष्टितोदरम् च सर्पमालधारिणम् शङ्करादिपूजितम् शिवात्मजम् सुखात्मकम् सावधानतारकम् सरस्वती प्रदायकम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। विघ्नमत्तिनागसिंहमोग्निनेत्रिनासिकम् विघ्नमेघजालनाशकारि चण्डमारुतम् विघ्नदाववह्निवारि वारि वारि वाहकम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। विघ्नसिन्धुवाटवाग्निमिन्दुखण्डमण्डितम् विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितम् शूर्पकर्णवक्रतुण्डकुम्भदण्डशोभितम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकम् उक्तिमुक्तियुक्तिशान्तियुक्तपूजितम् विभुम् देवदेववंशवृद्धिसिद्धिसाधकम् मुदा विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। देवदैत्ययोगिसिद्धचारणाभिसेवितम् सर्पखेटभोजभूतसङ्घसाधुवेष्टितम् ईप्सितार्थदायकम् विशेषकर्मकारकम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। श्रीविनायकाष्टकम् हि शङ्करेण निर्मितम् शङ्करस्य सौख्यदम् भक्तविघ्ननाशकम् ये पठन्ति सादरम् समस्तसिद्धिदम् स्तवम् ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति शम्। एकदन्तमीशपुत्रिमाकुवाहमीश्वरम् विघ्नसङ्घध्वान्तसूर्यमन्तरायनायकम् अच्युताद्यशेषदेव पूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। कामरूपधारिणम् नागयज्ञसूत्रिणम् कुङ्कुमोत्थकाय कान्तिशोभितम् वराननम् काञ्चनाभिभास्वरम् च वासवादिवन्दितम् विघ्नशैलवज्रिणम् विनायकम् नमाम्यहम्। नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितम् नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकम् नन्दगोपनागराज पूर्वकैर्नमस्कृतम् विघ्नशैलवज्रिणम्
सर्पवज्रीणं विनायकं नमाम्यहम् सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकं सावधानतारकं सरस्वती प्रदायकं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् विघ्नमत्तिनागसिंहमोक्रिनेत्रिनासिकं विघ्नमेघजालनाशकारि चण्डमारुतं विघ्नताववह्निवारि वारि वारि वाहकं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् विघ्नसिन्धुवाटवाग्निमिन्दुखण्डमण्डितं विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितं शूर्पकर्णवक्रतुण्डकुम्भगण्डशोभितं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकम् उक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुं देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रीणं विनायकं नमाम्यहम् देवदैत्ययोगिसिद्धचारणाभिसेवितं सर्पखेटभोजभूतसङ्घसाधुवेष्टितं ईप्सितार्थदायकं विशेषकर्मकारकं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् श्रीविनायकाष्टकं हि शङ्करेण निर्मितं शङ्करस्य सौख्यदं भक्तविघ्ननाशकं ये पठन्ति सादरं समस्तसिद्धिदं स्तवं ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति शम् एकदन्तमीशपुत्रिमाखुवाहमीश्वरं विघ्नसङ्घध्वान्तसूर्यमन्तरायनायकम् अच्युताद्यशेषदेवपूजिताङ्घ्रिपङ्कजं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकाय कान्तिशोभितं वराननं काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् नन्दिवाहनन्दने सुरेन्द्रनाथवन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकं नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकं सावधानतारकं सरस्वती प्रदायकं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् विघ्नमत्तिनागसिंहमोक्रिनेत्रिनासिकं विघ्नमेघजालनाशकारि चण्डमारुतं विघ्नताववह्निवारि वारि वारि वाहकं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् विघ्नसिन्धुवाटवाग्निमिन्दुखण्डमण्डितं विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितं शूर्पकर्णवक्रतुण्डकुम्भगण्डशोभितं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकम् उक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुं देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रीणं विनायकं नमाम्यहम् देवदैत्ययोगिसिद्धचारणाभिसेवितं सर्पखेटभोजभूतसङ्घसाधुवेष्टितं ईप्सितार्थदायकं विशेषकर्मकारकं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् श्रीविनायकाष्टकं हि शङ्करेण निर्मितं शङ्करस्य सौख्यदं भक्तविघ्ननाशकं ये पठन्ति सादरं समस्तसिद्धिदं स्तवं ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति शम् एकदन्तमीशपुत्रिमाखुवाहमीश्वरं विघ्नसङ्घध्वान्तसूर्यमन्तरायनायकम् अच्युताद्यशेषदेवपूजिताङ्घ्रिपङ्कजं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकाय कान्तिशोभितं वराननं काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् नन्दिवाहनन्दने सुरेन्द्रनाथवन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकं नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकं सावधानतारकं सरस्वती प्रदायकं विघ्नशैलवज्रीणं विनायकं नमाम्यहम् विघ्नमत्तिनागसिंहमोक्रिनेत्रिनासिकं विघ्नमेघजालनाशकारि चण्डमारुतं विघ्नताववह्निवारि वारि वारि वाहकं विघ्नशैलवज्रीणं विनायकं नमाम्यहम्
विघ्न सिन्धुवाडवाग्निमिन्दु खण्डमण्डितम् विघ्न गोपमष्ट सिद्धियुक्त भक्त सेवितम् शूर्पकर्ण वक्रतुण्ड कुम्भकण्ड शोभितम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् दक्ष यक्ष पक्षि मुख्य रक्षिताङ्घ्रियुग्मकम् मुक्ति मुक्ति युक्ति शान्ति युक्त पूजितम् विभुम् देवदेव वंश वृद्धि सिद्धि साधकम् मुदा विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् देवदैत्य योगि सिद्ध चारणाभिसेवितम् सर्पखेट भोज भूत संग साधु वेष्टितम् ईप्सितार्थदायकम् विशेष कर्म कारकम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् श्री विनायकाष्टकम् हि शङ्करेण निर्मितम् शङ्करस्य सौख्यदम् भक्त विघ्न नाशकम् ये पठन्ति सादरम् समस्त सिद्धिदम् स्तवम् ते त्वभीष्ट सिद्धि पात्र भावमाप्नुवन्ति शम् एकदन्तमीश पुत्रिमाखुवाहमीश्वरम् विघ्न संघधान्त सूर्यमन्तराय नायकम् अच्युताद्य शेष देव पूजिताङ्घ्रि पङ्कजम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् कामरूपधारिणम् नागयज्ञसूत्रिणम् कुङ्कुमोत्थकाय कान्ति शोभितम् वराननम् काञ्चनाभिभास्वरम् च वासवादिवन्दितम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितम् नन्दिभृङ्गि नन्दनाथ नारदादि नृत्यकम् नन्दगोपनागराज पूर्वकैर्नमस्कृतम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् सर्पवेष्टितोदरम् च सर्पमाल्यधारिणम् शङ्करादिपूजितम् शिवात्मजम् सुखात्मकम् सावधानतारकम् सरस्वती प्रदायकम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् विघ्नमत्तिनागसिंहमुग्निनेत्रनासिकम् विघ्न मेघजालनाशकारि चण्डमारुतम् विघ्न गाववह्नि वारि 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 वाहकम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् विघ्न सिन्धुवाडवाग्निमिन्दु खण्डमण्डितम् विघ्न गोपमष्ट सिद्धियुक्त भक्त सेवितम् शूर्पकर्ण वक्रतुण्ड कुम्भकण्ड शोभितम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् दक्ष यक्ष पक्षि मुख्य रक्षिताङ्घ्रियुग्मकम् मुक्ति मुक्ति युक्ति शान्ति युक्त पूजितम् विभुम् देवदेव वंश वृद्धि सिद्धि साधकम् मुदा विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् देवदैत्य योगि सिद्ध चारणाभिसेवितम् सर्पखेट भोज भूत संग साधु वेष्टितम् ईप्सितार्थदायकम् विशेष कर्म कारकम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् श्री विनायकाष्टकम् हि शङ्करेण निर्मितम् शङ्करस्य सौख्यदम् भक्त विघ्न नाशकम् ये पठन्ति सादरम् समस्त सिद्धिदम् स्तवम् ते त्वभीष्ट सिद्धि पात्र भावमाप्नुवन्ति शम् एकदन्तमीश पुत्रिमाखुवाहमीश्वरम् विघ्न संघधान्त सूर्यमन्तराय नायकम् अच्युताद्य शेष देव पूजिताङ्घ्रि पङ्कजम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् कामरूपधारिणम् नागयज्ञसूत्रिणम् कुङ्कुमोत्थकाय कान्ति शोभितम् वराननम् काञ्चनाभिभास्वरम् च वासवादिवन्दितम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् नन्दिवाहनन्दने सुरेन्द्रनाथ वन्दितम् नन्दिभृङ्गि नन्दनाथ नारदादि नृत्यकम् नन्दगोपनागराज पूर्वकैर्नमस्कृतम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् सर्पवेष्टितोदरम् च सर्पमाल्यधारिणम् शङ्करादिपूजितम् शिवात्मजम् सुखात्मकम् सावधानतारकम् सरस्वती प्रदायकम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् विघ्नमत्तिनागसिंहमुग्निनेत्रनासिकम् विघ्न मेघजालनाशकारि चण्डमारुतम् विघ्न दाववह्नि वारि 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 वाहकम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् विघ्न सिन्धुवाडवाग्निमिन्दु खण्डमण्डितम् विघ्न गोपमष्ट सिद्धियुक्त भक्त सेवितम् शूर्पकर्ण वक्रतुण्ड कुम्भकण्ड शोभितम् विघ्न शैलवज्रिणम् विनायकम् नमाम्यहम् दक्ष यक्ष पक्षि मुख्य रक्षिताङ्घ्रियुग्मकम् मुक्ति मुक्ति युक्ति शान्ति युक्त पूजितम् विभुम् देवदेव वंश वृद्धि सिद्धि
साधकं मुदा विघ्नशैलवज्रिणं विनायकं नमाम्यहम् देवदैत्ययोगिसिद्धचारणाभिसेवितं सर्पखेटभोजभूतसङ्घसाधुवेष्टितम् ईप्सितार्थदायकं विशेषकर्मकारकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् श्रीविनायकाष्टकं हि शङ्करेण निर्मितं शङ्करस्य सौख्यदं भक्तविघ्ननाशकं ये पठन्ति सादरं समस्तसिद्धिदं स्तवं ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति शम् एकदन्तमीशपुत्रिमाखुवाहमीश्वरम् विघ्नसङ्घध्वान्तसूर्यमन्तरायनायकम् अच्युताद्यशेषदेव पूजिताङ्घ्रिपङ्कजम् विघ्नशैलवज्रिणं विनायकं नमाम्यहम् कामरूपधारिणं नागयज्ञसूत्रिणं कुङ्कुमोत्थकाय कान्तिशोभितं वराननं काञ्चनाभिभास्वरं च वासवादिवन्दितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् नन्दिवाहनन्दने सुरेन्द्रनाथवन्दितं नन्दिभृङ्गिनन्दनाथ नारदादिनृत्यकं नन्दगोपनागराजपूर्वकैर्नमस्कृतं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् सर्पवेष्टितोदरं च सर्पमालधारिणं शङ्करादिपूजितं शिवात्मजं सुखात्मकं सावधानतारकं सरस्वतीप्रदायकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नमत्तिनागसिंहमुग्निनेत्रनासिकं विघ्नमेघजालनाशकारि चण्डमारुतं विघ्नताववह्निवारि वारि वारि वाहकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् विघ्नसिन्धुवाटवाग्निमिन्दुखण्डमण्डितं विघ्नगोपमष्टसिद्धियुक्तभक्तसेवितं शूर्पकर्णवक्रतुण्डकुम्भदण्डशोभितं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् दक्षयक्षपक्षिमुख्यरक्षिताङ्घ्रियुग्मकं भुक्तिमुक्तियुक्तिशान्तियुक्तपूजितं विभुं देवदेववंशवृद्धिसिद्धिसाधकं मुदा विघ्नशैलवज्रिणं विनायकं नमाम्यहम् देवदैत्ययोगिसिद्धचारणाभिसेवितं सर्पखेटभोजभूतसङ्घसाधुवेष्टितं ईप्सितार्थदायकं विशेषकर्मकारकं विघ्नशैलवज्रिणं विनायकं नमाम्यहम् श्रीविनायकाष्टकं हि शङ्करेण निर्मितं शङ्करस्य सौख्यदं भक्तविघ्ननाशकं ये पठन्ति सादरं समस्तसिद्धिदं स्तवं ते त्वभीष्टसिद्धिपात्रभावमाप्नुवन्ति शम्।